श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। श्री सरस्वत्यै नमः। राष्ट्रीय संस्कृत संस्थानं नवदेहली संस्कृत स्वाध्यायः प्रथमदीक्षा सम्भाषणं किञ्चित् पाठयतु। अनीता वत्से आगच्छतु, स्थालिकां स्थापयतु, भोजनं सिद्धं। पुत्री अम्बा किम् अस्मिन् चषके शर्करा आसीत्? चषकं परितः पिपीलिकाः सन्ति। अनीता अहो विस्मृतवती आसम्। चषकं क्षालयित्वा स्थापयतु, अनुजम् अपि आह्वयतु। पुत्री दिलीप उत्पीठिकां परितः पुस्तकानि स्थापितवान् खलु? सदा भवान् पुस्तकानि अव्यवस्थितया एव स्थापयति। आगच्छतु भोजनार्थम्। अनीता दिलीप स्थालिकां परितः मां पातयतु, सम्यक् भोजनं करोतु। दिलीपः भगिनी परितः शब्दस्य एकं वाक्यं वदतु। विद्यालये मम स्नेहितः मां पृष्टवान्, अहम् एवम् उक्तवान्, देवालयं परितः प्रदक्षिणं करोमि इति। एतत् वाक्यम् अशुद्धम् उत शुद्धमस्ति? राधिका वाक्यं शुद्धमेव अस्ति। एतादृशानि अन्यानि वाक्यानि यथा गृहं परितः प्राकारः अस्ति, दीपं परितः कीटाः सन्ति, शिक्षकं परितः छात्राः सन्ति। अनीता इदानीं मौनेन खादन्तु, अनन्तरं पाठयतु भवती। दिलीपः भोजनानन्तरं मम प्रकोष्ठम् आगच्छतु, किञ्चित् पाठयतु। धन्यः अस्मि। स्वस्ति।